ओम ध्याये नित्यं गणेशं परमगुणयुतं ज्ञानसंस्थं त्रिनेत्रं एकं देवम् अनेकं परमरुचियुतं देवदेव प्रसन्नं चुण्डाद्धनढाढ्या गण्डोद्गलितमदजालोलमुत्तालजालं श्रीमन्तं विघ्नराजं साकालसुखकरं श्रीगणेशं नमामि साकालसुखकरं श्रीगणेशं नमामि ध्याये नित्यं गणेशं परमगुणयुतं ज्ञानसंस्थं त्रिनेत्रं एकं देवम् अनेकं परमरुचियुतं देवदेव प्रसन्नं चुण्डाद्धनराजा गण्डोद्गलितमदजालोलमुत्तालजालं श्रीमन्तं विघ्नराजं साकालसुखकरं श्रीगणेशं नमामि ओम ऐं ह्रीं क्लीं भूर्भुवस्वान्धचतुर्णीं देवच्चिनिमेः उदयो यो नः प्रचोदयात् ओम ऐं कैलरीं क्लीं सकर्णीं सौः सकालहरीं त्रीं गणेश्वरो गणाध्यक्षो गणराज्यो गणप्रियः गणनाथो गणस्वामी गणेशो गणनायकः ओम ऐं ह्रीं क्लीं भूर्भुवस्वान्धचतुर्णीं देवच्चिनिमेः दियो यो नः प्रचोदयात् ओम ऐं कैलरीं क्लीं सकर्णीं सौः सकालहरीं त्रीं गणमूर्ति गणपते गणत्राता गणजया गणनाथो गणक्रीडो गणदेवो गणाधिपः ओम ऐं ह्रीं क्लीं भूर्भुवस्वान्ध ओम ऐं ह्रीं क्लीं भूर्भुवस्वान्धचतुर्णीं देवच्चिनिमेः यो यो नः प्रचोदयात् ओम ऐं कैलहरीं क्लीं असकारणीं सौः सकलारीं श्रीं गणज्येष्ठो गणश्रेष्ठो गणप्रेष्ठो गणाधिराट् गणराट् गणगुप्ताङ्गो गणाङ्गो गणदैवतं वा ओम ऐं ह्रीं क्लीं भूर्भुवस्वान्धचतुर्णीं देवच्चिनिमेः यो यो नः प्रचोदयात् ओम ऐं कैलहरीं क्लीं असकारणीं सौः सकलाहरीं श्रीं गणबन्धु गणसुहृत् गणप्रदः गणप्रियसखः सस्वत् गणप्रिय सुहृत् सदा ओम ऐं ह्रीं क्लीं भूर्भुवस्वान्धचतुर्णीं देवच्चिनिमेः यो यो नः प्रचोदयात् ओम ऐं कैलहरीं क्लीं असकारणीं सौः सकलाहरीं श्रीं गणप्रियरतो नित्यं गणप्रीतिवर्धनः गणमण्डलभज्यस्थो गणकीलीपरायणः ओम ऐं ह्रीं क्लीं भूर्भुवस्वान्धचतुर्णीं देवच्चिनिमेः दियो यो नः प्रचोदयात् ओम ऐं कैलहरीं क्लीं असकारणीं सौः सकलाहरीं श्रीं गणाग्रणी गणेशानो गणगीतो गणोच्यः गण्यो गणितो गणशीलो गणो ततः ओम ऐं ह्रीं क्लीं भूर्भुवस्वान्धचतुर्णीं देवच्चिनिमेः दियो यो नः प्रचोदयात् ओम ऐं कैलहरीं क्लीं असकारणीं सौः सकलाहरीं श्रीं गणपीतिप्रमथनो गणभीत्यापारकः गणनाथो गणप्रौढो गणभर्ता गणप्रभुः ओम ऐं ह्रीं क्लीं भूर्भुवस्वान्धचतुर्णीं देवच्चिनिमेः दियो यो नः प्रचोदयात् ओम ऐं कैलहरीं क्लीं असकारणीं सौः सकलाहरीं श्रीं गणसेनो गणजनो गणप्राज्ञो गणैकराट् गणाग्रजो गणनामाचा गणपालनतत्परः ओम ऐं ह्रीं क्लीं भूर्भुवस्वान्धचतुर्णीं देवच्चिनिमेः दियो यो नः प्रचोदयात् ओम ऐं कैलहरीं क्लीं असकारणीं सौः सकलाहरीं श्रीं गणसेनो गणजनो गणप्राज्ञो गणैकराट् गणाग्रजो गणनामाचा गणपालनतत्परः ओम ऐं ह्रीं क्लीं भूर्भुवस्वान्धचतुर्णीं देवच्चिनिमेः दियो यो नः प्रचोदयात् ओम ऐं कैलहरीं क्लीं असकारणीं सौः सकलाहरीं श्रीं गणचित् गणगर्भस्थो गणप्रवणमानसः गणगरुपरिहर्ता गणो गणनमस्कृतः ओम ऐं ह्रीं क्लीं भूर्भुवस्वान्धचतुर्णीं देवच्चिनिमेः ओम ऐं ह्रीं क्लीं भूर्भुवस्वान्धचतुर्णीं देवच्चिनिमेः दियो यो नः प्रचोदयात् ओम ऐं कैलहरीं क्लीं असकारणीं सौः सकलाहरीं श्रीं गणाच्युताङ्गरिगुणो गणरक्षणकुरुत सदा गणजाता गणगुरुगणप्रणयतत्परः स्वाहा ओम ऐं ह्रीं क्लीं भूर्भुवस्वान्धचतुर्णीं देवच्चिनिमेः दियो यो नः प्रचोदयात् ओम ऐं कैलहरीं क्लीं असकारणीं सौः सकलाहरीं श्रीं गणागणपरित्राता गणाधिरणोत्तरः गणसेतु गणनदु गणकेतु गणाग्रगः ओम ऐं ह्रीं क्लीं भूर्भुवस्वान्धचतुर्णीं देवच्चिनिमेः दियो यो नः प्रचोदयात् ओम ऐं कैलहरीं क्लीं असकारणीं सौः सकलाहरीं श्रीं गणहेतु गणग्राही गणानुप्रकारकः गणागणपूर्धनः गणवरप्रदः ओम ऐं ह्रीं क्लीं भूर्भुवस्वान्धचतुर्णीं देवच्चिनिमेः दियो यो नः प्रचोदयात् ओम ऐं कैलहरीं क्लीं असकारणीं सौः सकलाहरीं श्रीं गणस्तुतो गणप्राणो गणसर्वस्वदायकः गणवल्लभमूर्तिश्च गणभूति गणेशतः ओम ऐं ह्रीं क्लीं भूर्भुवस्वान्धचतुर्णीं देवच्चिनिमेः दियो यो नः प्रचोदयात् ओम ऐं कैलहरीं क्लीं असकारणीं सौः सकलाहरीं श्रीं गणसौख्यप्रदाता गणदुःखप्रणासरः गणप्रदीतरामाचा गणाभीष्टगणसुधा ओम ऐं ह्रीं क्लीं भूर्भुवस्वान्धचतुर्णीं देवच्चिनिमेः दियो यो नः प्रचोदयात् ओम ऐं कैलहरीं क्लीं असकारणीं सौः सकलाहरीं श्रीं गणमान्यो गणज्ञातो गणविदो गणोत्कणः गणपालो गणपरगणघोरोदायकः ओम ऐं ह्रीं क्लीं भूर्भुवस्वान्धचतुर्णीं देवच्चिनिमेः दियो यो नः प्रचोदयात् ओम ऐं कैलहरीं क्लीं असकारणीं सौः सकलाहरीं श्रीं गणगणसन्तुष्टो गणसच्चन्दकसदा गणराजो गणश्रीतो गणाभयङ्करष्टवात्वा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा चतुर्णीं
भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं ह्रीं क्लीं अस्सकलनीं सौः सकलनीं त्रीं गणमूर्तां शक्तस्य गणसैन्य परस्परः गुणातीतो गुणमयः गुणत्रय विभागः पुरुतो ॐ ऐं क्लीं भूर्भुवः स्वः चतुर्णेयं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं क्लीं अस्सकलनीं सौः सकलनीं त्रीं गुणे गुणा गुणितत्रिगुणशाली गुणप्रियः गुणपूर्णो गुणामृतो गुणभो गुणतोरगः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वः चतुर्णेयं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं अस्सकलनीं सौः सकला ह्रीं त्रीं गुणा गुणवपु गुणशरीरो गुणमनितः गुणश्रेष्ठा गुणेशानो गुणेशादो गुणेश्वरः ॐ ऐं क्लीं भूर्भुवः स्वः चतुर्णेयं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं अस्सकलनीं सौः सकलनीं त्रीं गुणश्रेष्ठ जगत्संगो गुणसंगो गुणैकराट् गुणप्रवृत्तो गुणभो गुणैकृतचराचरः ॐ ऐं क्लीं भूर्भुवः स्वः चतुर्णेयं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं अस्सकलनीं सौः सकलनीं त्रीं गुणप्रवणसन्तुष्टो गुणहीनपराङ्कः गुणैकपूर्गणश्रेष्ठो गुणज्येष्ठो गुणप्रभुः ॐ ऐं क्लीं भूर्भुवः स्वः चतुर्णेयं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं अस्सकलनीं सौः सकला ह्रीं त्रीं गुज्जो गुणसम्पुज्जो गुणकेनं सदा गुणप्रणयवान् गुणप्रकृतिः गुणभाजनम् ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वः चतुर्णेयं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं अस्सकलनीं सौः सकलानीं त्रीं गुणप्रणतभाषाभ्यो गुणगीतो गुणोत्पलः गुणवान् गुणसम्पन्नो गुणान्नन्दितवान् सः ॐ ऐं क्लीं भूर्भुवः स्वः चतुर्णेयं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं अस्सकलनीं सौः सकलनीं त्रीं गुणसञ्चार चतुर्गुणसञ्चय सम्प्रः गुणगौरव गुणाधारो गुणसंहृतचेतनः ॐ ऐं क्लीं भूर्भुवः स्वः चतुर्णेयं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं अस्सकलनीं सौः सकला ह्रीं त्रीं गुणगुणभूरित्यं गुणाङ्करजुगुणपार्थ गुणप्रचारी गुणैर्गुणा गुणवेकृत्वा ॐ ऐं क्लीं भूर्भुवः स्वः चतुर्णेयं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं अस्सकलनीं सौः सकलानीं त्रीं गुणाकरो गुणकरो गुणप्रवणवर्तनः गुणगूढचरो गौणसर्व संसारचेततः ॐ ऐं क्लीं भूर्भुवः स्वः चतुर्णेयं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं अस्सकलनीं सौः सकलनीं त्रीं गुणसम्म ॐ ऐं क्लीं भूर्भुवः स्वः चतुर्णेयं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं अस्सकलनीं सौः सकलनीं त्रीं गुणगक्षणसमार्धो गुणलक्षणतत्त्वविद्धो गुणहारे गुणकलो गुणसङ्गः सदा ॐ ऐं क्लीं भूर्भुवः स्वः चतुर्णेयं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं अस्सकलनीं सौः सकलनीं त्रीं गुणसंस्कृतसंसार गुणतत्त्ववेशकः गुणगर्वधरो गौणसुकृतकृतयो गुणः ॐ ऐं क्लीं भूर्भुवः स्वः चतुर्णेयं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं अस्सकलनीं सौः सकला ह्रीं त्रीं गुणादिशो गुणले गुणवेष्टालस गुणगौरव धाता गुणदाता गुणप्रदः ॐ ऐं क्लीं भूर्भुवः स्वः चतुर्णेयं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं अस्सकलनीं सौः सकलानीं त्रीं गुणसम्बन्धो गुणात् गुणमान्तरं गुणोर्जो गुणस्थायी गुणदायी गुणोत्कणः ॐ ऐं क्लीं भूर्भुवः स्वः चतुर्णेयं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं अस्सकलनीं सौः सकलनीं त्रीं गुणचक्रधरो गुणावतारो गुणबान्धवः गुणबन्धु गुणप्राज्ञो गुणालयः ॐ ऐं क्लीं भूर्भुवः स्वः चतुर्णेयं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं अस्सकलनीं सौः सकला ह्रीं त्रीं गुणदाता गुणप्राणो गुणगोपो गुणाश्रियः गुणयाहि गुणदायि गुणपो गुणपालकः ॐ ऐं क्लीं भूर्भुवः स्वः चतुर्णेयं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं अस्सकलनीं सौः सकलनीं त्रीं गुणावृतधनो गौणो गीर्वाणो गुणगौरवः गुणवत्पूज्यतपदो गुणवत्प्रीतिदायकः ॐ ऐं क्लीं भूर्भुवः स्वः चतुर्णेयं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं अस्सकलनीं सौः सकला ह्रीं त्रीं गुणवत्कीर्तिकीर्तिस्या गुणवत्तरसौर्धः गुणवत्परधोनित्यं गुणवत्प्रीतिपालकः ॐ ऐं क्लीं भूर्भुवः स्वः चतुर्णेयं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं अस्सकलनीं सौः सकलनीं त्रीं गुणवद्गुणसन्तुष्टो गुणवत्प्रीतिस्वः गुणवद्रक्षणपरो गुणवत्प्रणयप्रियः ॐ ऐं क्लीं भूर्भुवः स्वः चतुर्णेयं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं अस्सकलनीं सौः सकलनीं त्रीं गुणवच्चक्रसञ्चार गुणवत्कीर्तिवर्धनः
गुणवद्गुणचित्तस्थो गुणवद्गुणरक्षकः ॐ ऐं ह्रीं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं गुणवत्पोषणगुरो गुणवत्सिद्धरुद्रः गुणवत्सिद्धदाता गुणवद्गौरवप्रदः ॐ ऐं ह्रीं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं गुणवत्प्रणस्वान्तो गुणवत्गुणभूषणः गुणवद्गणवद्देशेनः सकरणक्षमः ॐ ऐं ह्रीं क्लीं भूर्भुवस्वाहा ओम दत्तवत्रुणेन्मर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं क्लीं गुणस्तुतो गुणबुद्ध्यप्रलयां मदनुस्पृहः गजो गणपति गजतिर्सारदः ॐ ऐं ह्रीं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं क्लीं गजास्यो गजगन्नोदो गजराजो गजाननः गजरोपधरो गजिन्दोद्धरध्वनिः ॐ ऐं ह्रीं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं क्लीं गजाधीशो गजाधारो गजासुरयोधरः गजदन्तो गजवरो गजकुम्भो गजध्वनिः ॐ ऐं ह्रीं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं क्लीं गजवाजो गजवजो गजश्री गजगजतः गजावजहरोनित्यं गजपुष्टिप्रदायकः ॐ ऐं ह्रीं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं क्लीं गजोत्पत्ति गजप्रभा गजहेतु गजाद्भा गजमुख्यो गजगुणप्रभुः गजदैत्यः ॐ ऐं ह्रीं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं क्लीं गजकेतु गजाध्यक्षो गजेतु गजाकृतिः गजवंशो गजप्राणः गजसेव्यो गजप्रभुः ॐ ऐं ह्रीं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं क्लीं गजमुक्तो गजेशानो गजेशो गजमुन्वः गजदन्तधरो गजान्मद्भो गजवेशवृत्तो ॐ ऐं ह्रीं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं क्लीं गजच्छन्नो गजाग्रस्तो गजायी गजाजयः गजराट् गजतस्थो गजगन्धिकमञ्जुलः ॐ ऐं ह्रीं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं क्लीं गच्छतोचितदैत्यासुरगच्छत्रादुष्टः गानाख्यो गानदुष्टो गानदुष्टवेचकः ॐ ऐं ह्रीं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं क्लीं गानस्रागे गानरुचो गानरुचो गानज्ञानपरायणः गानागमाख्यो गानाङ्गो गानप्रवणचेतनः ॐ ऐं ह्रीं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं क्लीं गानकुड्गानचित्रो गानविद्याविशारदः गानध्ययो गानगम्यो गानध्यानपरायणः ॐ ऐं ह्रीं क्लीं भूर्भुवस्वाहा ॐ दत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकलह्रीं सौः सकलह्रीं क्लीं गानभूर्गानशैलस्य गानशाली गतश्रमः गानविज्ञानसम्पन्नो गानश्रवणलालसः ॐ ऐं ह्रीं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं क्लीं गानयित्वा गानमयः गानप्रणयवान् सदा गानध्याता गानबुद्धिः गानोत्सगमनः पुनः स्वाहा ॐ ऐं ह्रीं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकलह्रीं सौः सकलह्रीं क्लीं गानोत्सगो गानभूमिः गानशिवो गणोत्सवः गानाङ्गज्ञानवानवान् गानभारवान् गानपेश्वरः ॐ ऐं ह्रीं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं क्लीं गानवत्प्रणयो गानसमुद्रो गानभूषणः गानसिन्धु गानपरो गानप्राणो गानाश्रियः ॐ ऐं ह्रीं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं क्लीं गानैकपूर्गानमुख्यो गानचित्रो गणैकदृक्को गानभक्तो गानवृत्तिः गानवत्प्रियः ॐ ऐं ह्रीं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं क्लीं गानान्तरात्मा गानाढ्यो गानप्रासवसदा गानमाया गानधरो गानविद्याविशोधकः ॐ ऐं ह्रीं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं
क्लीं अस करणीं सौः सकलानीं त्रीं गानाहिताग्रो गानेन्द्रो गानलीनो गतिप्रियः गानादिशो गानलियो गानधारो गतीश्वरः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं क्लीं अस करणीं सौः सकलानीं त्रीं गानवन्मानतो गानभूति गानैकभूतमान् गानतानतुतो गानतानतान विमोहितः स्वाहा ओम ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं अस करणीं सौः सकलानीं त्रीं गुरुधरश्रेणी गुरु तत्पार्थ दर्शन गुरुस्तुतो गुरुगुणो गुरुभायो गुरुप्रिय स्वाहा ओम ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं अस करणीं सौः सकलानीं त्रीं गुरुकीर्ति गुरुभुजो गुरुभट्टः गुरुप्रभो गुरुलक्षणसम्पन्नो गुरुद्रोह पराङ्मुखः ओम ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं अस करणीं सौः सकलाहरीं त्रीं गुरुविद्या गुरुप्राणो गुरुबाहुलोत्या गुरुदैत्य प्राणहारो गुरुदैत्यापहारकः ओम ऐं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं अस करणीं सौः सकलानीं त्रीं गुरुगर्वरो प्रवरो गुरुदर्पः गुरुगौरो दाता गुरुभिक्यापहारकः ओम ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं अस करणीं सौः सकलानीं त्रीं गुरुसुन्दो गुरुस्कन्दो गुरुजिङ्गुरुप्रदः गुरुभावो गुरुगणो गुरुश्री गुरुगणभक्तो ओम ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं अस करणीं सौः सकलानीं त्रीं गुरुपीनां गुरुप्रणयलालसः गुरुमुख्यो गुरुगुणस्थायी गुरुगुणसदा ओम ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं अस करणीं सौः सकलानीं त्रीं गुरुसंसेव्यत्ता गुरुमानप्रदायकः गुरुधर्म सदारथ्यो गुरुधर्म निकेतनः ओम ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं अस करणीं सौः सकलानीं त्रीं गुरुसैन्यगुरुजिते गुरुधर्माग्रगण्योतो गुरुधर्म धुरन्धरः ओम ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं अस करणीं सौः सकलानीं त्रीं गरिष्ठो गुरुसन्तानसुमनो गुरुपूजितः गुरुधर्माधरो गुरुधर्माधारो गदापहः स्वाहा ओम ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं अस करणीं सौः सकलानीं त्रीं गुरुशास्त्रविचारज्ञो गुरुशास्त्रकृतोत्तमः गुरुशास्त्रार्थकर्यो गुरुशास्त्रालय सदा ओम ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं अस करणीं सौः सकलानीं त्रीं गुरुमन्त्रो गुरुश्रेष्ठो गुरुमन्त्रफलप्रदः गुरुश्री गमनोत्तमः प्रायश्चित्त निवारकः ओम ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं अस करणीं सौः सकलानीं त्रीं गुरुसंसारसुखदो गुरुश्लाघः गुरुसंसारसुखदो गुरुसंसारदुःखबुद्धो गुरुश्लाघः परो गौरभानुकटापकं समृद्धो ओम ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं अस करणीं सौः सकलानीं त्रीं गुरुप्रसन्नमुत्तिष्ठः गुरुशापविमोचकः गुरुकान्ति गुरुमयो गुरुशासनपालकः ओम ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं अस करणीं सौः सकलानीं त्रीं गुरुतन्त्रो गुरुप्राज्ञो गुरुभो गुरुदैवतं गुरुविक्रम संचारो गुरुविक्रमः ओम ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं अस करणीं सौः सकलानीं त्रीं गुरुक्रमो गुरुप्रेष्ठो गुरुपाखण्डकण्डकः गुरुगर्जनसम्पन्नो ब्रह्माण्डो गुरुगर्जत स्वाहा ओम ऐं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं अस करणीं सौः सकलानीं त्रीं गुरुपुत्रपरिसुखो गुरुपुत्रव्यामः गुरुपुत्रफलप्रदः गुरुपुत्रवरप्रदः ओम ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं अस करणीं सौः सकलानीं त्रीं गुरुपुत्रार्थसम्नो गुरुपुत्रार्थनासनः गुरुपुत्रप्रणतः गुरुभक्तिपरायणः ओम ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं अस करणीं सौः सकलानीं त्रीं गुरुविज्ञानभो गौरभानुवरप्रदः गौरभानुस्तुतो गौरभानुत्रासापहारकः ओम ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं अस करणीं सौः सकलानीं त्रीं गौरभानुप्रियो
गौरवान गौरवर्धनः गौरवान बलत्रदा गौरवान गौरवर्धनः स्वाहा ओम ऐं ह्रीं क्लीं गौरवान बलत्रदा गौरवान सकल स्वाहा ओम ऐं ह्रीं क्लीं गौरभवस्वाहं तत्समुद्रमेघ्नमग्नो देवच्छदिमेः धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं सकरणीं सौः सकरणीं त्रीं गौरवान प्रभो गौरवान विति प्रणासरः गौरीति समुत्पन्नो गौरी हृदयनंदन स्वाहा ओम ऐं ह्रीं क्लीं गौरभवस्वाहं तत्समुद्रमेघ्नं भर्गो देवच्छदिमेः धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं सकरणीं सौः सकरणीं त्रीं गौरी स्तनन्दयो गौरी मनोवञ्चितपुरुषो गौरो गौरगुणो गौर प्रकाशो गौर भैरवः ओम ऐं ह्रीं क्लीं गौरभवस्वाहं तत्समुद्रमेघ्नं देवच्छदिमेः धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं सकरणीं सौः सकरणीं त्रीं गौरी स्तनन्दयो गौरी प्रियपुत्रो गदाधरः गौरी वरप्रदो गौरी प्रणयो गौरसचिवः ओम ऐं ह्रीं क्लीं गौरभवस्वाहं तत्समुद्रमेघ्नं भर्गो देवच्छदिमेः धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं सकरणीं सौः सकरणीं त्रीं गौरी गणेश्वरो गौरी प्रणो गौरभावसः गौरात्मा गौरकीर्तिसः गौरभावो गरीस्तदुपो ओम ऐं ह्रीं क्लीं गौरभवस्वाहं तत्समुद्रमेघ्नं देवच्छदिमेः धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं सकरणीं सौः सकरणीं त्रीं गौतमो गौतमीनाथो गौतमी प्राणवल्लभः गौतमाभीष्टप्रदो गौतमाभयदायिकः ओम ऐं ह्रीं क्लीं गौरभवस्वाहं तत्समुद्रमेघ्नं भर्गो देवच्छदिमेः धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं सकरणीं सौः सकरणीं त्रीं गौतम प्रणय प्रभो गौतमाश्रमदुःखः गौतमे तीर्थचारी गौतमी तीर्थनायिकः ओम ऐं ह्रीं क्लीं गौरभवस्वाहं तत्समुद्रमेघ्नं भर्गो देवच्छदिमेः धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं सकरणीं सौः सकलाहणीं त्रीं गौतमात्पुत्रो गौतमाधरासुरः गोपति गोदरो गोप गोपाल प्रीतरसुरः ओम ऐं ह्रीं क्लीं गौरभवस्वाहं तत्समुद्रमेघ्नं भर्गो देवच्छदिमेः धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं सकरणीं सौः सकरणीं त्रीं गोपालो गोपणादिशो गोकस्मरणवर्तकः गोसहस्रो गोपरो गोपगोपी सुकामः ओम ऐं ह्रीं क्लीं गौरभवस्वाहं तत्समुद्रमेघ्नं देवच्छदिमेः धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं सकरणीं सौः सकलानीं त्रीं गोवर्धनो गोपगोपो गोपो गोकुलवर्धनः गोचरो गोचराध्यक्षो गोचर प्रीतिवृत्ति कृतो ओम ऐं ह्रीं क्लीं गौरभवस्वाहं तत्समुद्रमेघ्नं देवच्छदिमेः धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं सकरणीं सौः सकलानीं त्रीं गोमे गोकुलसूत्रादा गोसन्ताः प्रमृतकः गोष्ठो गोष्ठाश्रय गोष्ठपति गोधनवर्धनः ओम ऐं ह्रीं क्लीं गौरभवस्वाहं तत्समुद्रमेघ्नं भर्गो देवच्छदिमेः धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं सकरणीं सौः सकलानीं त्रीं गोष्ठप्रियो गोष्ठमयो गोष्ठामयवर्तकः गोलोको गोलोको गोवर्धवर्तः गोसुकामः स्वाहा ओम ऐं ह्रीं क्लीं गौरभवस्वाहं तत्समुद्रमेघ्नं भर्गो देवच्छदिमेः धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं सकरणीं सौः सकरणीं त्रीं गोष्ठप्रियो गोष्ठमयो गोष्ठामयवर्तकः गोलोको गोलोको गोवर्धवर्तः गोसुकामः स्वाहा ओम ऐं ह्रीं क्लीं गौरभवस्वाहं तत्समुद्रमेघ्नं देवच्छदिमेः धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं सकरणीं सौः सकलानीं त्रीं गोदो गोदो गुणप्रेष्ठो गोदत्ता गोमयप्रियः गोत्रं गोत्रपति गोत्रप्रभो गोत्रभयावहः स्वाहा ओम ऐं ह्रीं क्लीं गौरभवस्वाहं तत्समुद्रमेघ्नं देवच्छदिमेः धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं सकरणीं सौः सकलानीं त्रीं गोत्रवृत्तिकरो गोत्रप्रियो गोत्रार्चनसुरः गोत्रधारवरो गोत्रप्रवरो गोत्रदैवतम् ओम ऐं ह्रीं क्लीं गौरभवस्वाहं तत्समुद्रमेघ्नं भर्गो देवच्छदिमेः धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं सकरणीं सौः सकरणीं त्रीं गोत्रविख्या धर्माजा गोत्री गोत्रप्रपालकः गोत्रसेतु गोत्रकेतु गोत्रहेतु गतक्रमः स्वाहा ओम ऐं ह्रीं क्लीं गौरभवस्वाहं तत्समुद्रमेघ्नं देवच्छदिमेः धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं सकरणीं सौः सकलानीं त्रीं गोत्रत्राणकरो गोत्रपति गोत्रहेतु पूजितः गोत्रभिदाता गोत्रभिद्वरदायिकः ओम ऐं ह्रीं क्लीं गौरभवस्वाहं तत्समुद्रमेघ्नं देवच्छदिमेः धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं सकरणीं सौः सकलानीं त्रीं गोत्रभिः पूजितपदो गोत्रभिः शत्रुसूत्रः गोत्रभिः प्रीतारुत्यं गोत्रभिः गोत्रपालकः ओम ऐं ह्रीं क्लीं गौरभवस्वाहं तत्समुद्रमेघ्नं देवच्छदिमेः धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं सकरणीं सौः सकलानीं त्रीं गोत्रभिः गतयतो गोत्रभिद्राजरटकः गोत्रभिः जयदाता जागोत्रभिः प्रणय सदा ओम ऐं ह्रीं क्लीं गौरभवस्वाहं तत्समुद्रमेघ्नं देवच्छदिमेः धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं सकरणीं सौः सकलानीं त्रीं गोत्रभिः निगता गोत्रभिः अणुमदायिकः गोत्रभिः गोपरपुरः गोत्रभिः सैन्यनायिकः ओम ऐं ह्रीं क्लीं गौरभवस्वाहं तत्समुद्रमेघ्नं भर्गो देवच्छदिमेः धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं सकरणीं सौः सकलानीं त्रीं गोत्रादिप्रियो गोत्रपुत्रो गिरिप्रियः
गिरन्दांजो गिरन्द कुरुत गिरन्द गिरन्दाद गिरन्द विग्रह स्वाहा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा चतुर्णी नमो देवीक्षितमे दियो यो नः प्रचोदयात् ओम ऐं क्लीं क्लीं सकरणीं सौः सकरणीं त्रीं गिरन्दाद गिरन्द संचारो गिरन्द श्रवणोर्वः गिरन्दाद प्रियो गिरन्द प्रियो गिरन्दार्थ तत्त्ववित्तो ओम ऐं क्लीं भूर्भुवः स्वाहा चतुर्णी भर्गो देवीक्षितमे दियो यो नः प्रचोदयात् ओम ऐं क्लीं सकरणीं सौः सकरणीं त्रीं गिरन्द संसेयन्ते गिरन्दाक्ता ग्रह किरणे गिरन्दित गणो गिरन्दगीतो गिरन्दादि पूजितः ओम ऐं क्लीं भूर्भुवः स्वाहा चतुर्णी भर्गो देवीक्षितमे दियो यो नः प्रचोदयात् ओम ऐं क्लीं सकरणीं सौः सकरणीं त्रीं गिरन्द आरम्भस्तुतो गिरन्दग्राही गिरन्दार्थ पारदृको गिरन्द गिरन्द विज्ञानो गिरन्द सन्दर्भ शोधकः ओम ऐं क्लीं भूर्भुवः स्वाहा चतुर्णी भर्गो देवीक्षितमे दियो यो नः प्रचोदयात् ओम ऐं क्लीं सकरणीं सौः सकरणीं त्रीं गिरन्द कुलपूजितो गिरन्द करो गिरन्द पारायण परो गिरन्द सन्धे पंचकः ओम ऐं क्लीं भूर्भुवः स्वाहा चतुर्णी भर्गो देवीक्षितमे दियो यो नः प्रचोदयात् ओम ऐं क्लीं सकरणीं सौः सकलाहरीं त्रीं गिरन्द कृत्वरधाता जाग्रन्द कृत्वन्दित सदा गिरन्दानुरक्तो गिरन्दान् भो गिरन्दानुप्रदायिकः ओम ऐं क्लीं भूर्भुवः स्वाहा चतुर्णी भर्गो देवीक्षितमे दियो यो नः प्रचोदयात् ओम ऐं क्लीं सकरणीं सौः सकलाहरीं त्रीं ग्रन्थान्तरात्मा ग्रन्थार्थ पंडितो ग्रन्थ सौहृदः गिरन्द पारंगमो गिरन्द गुण गिरन्द गृहस्वाहा ओम ऐं क्लीं भूर्भुवः स्वाहा चतुर्णी भर्गो देवीक्षितमे दियो यो नः प्रचोदयात् ओम ऐं क्लीं सकरणीं सौः सकरणीं त्रीं ग्रन्थ सेतु ग्रन्थ हेतु ग्रन्थ केतु ग्रह ग्रह गिरन्द पूज्यो ग्रन्थ केयो ग्रन्थ ग्रन्थलालसः ओम ऐं क्लीं भूर्भुवः स्वाहा चतुर्णी भर्गो देवीक्षितमे दियो यो नः प्रचोदयात् ओम ऐं क्लीं सकरणीं सौः सकरणीं त्रीं ग्रन्थ भूमि ग्रह श्रेष्ठो गिराकेतु ग्रह श्रियः ग्रन्थकारो ग्रन्थकार मंजो गिरन्द प्रसारकः ओम ऐं क्लीं भूर्भुवः स्वाहा चतुर्णी भर्गो देवीक्षितमे दियो यो नः प्रचोदयात् ओम ऐं क्लीं सकरणीं सौः सकरणीं त्रीं ग्रन्थ श्रवज्ञो ग्रन्थाङ्गो गिरन्द भ्रमनिवारकः ग्रन्थ भ्रमण सर्वाङ्गो गिरन्द प्रणयित प्रस्वाहा ओम ऐं क्लीं भूर्भुवः स्वाहा चतुर्णी भर्गो देवीक्षितमे दियो यो नः प्रचोदयात् ओम ऐं क्लीं सकरणीं सौः सकलाहरीं त्रीं गीतं गीतगणो गीते गीतविशारदः गीतप्रियासो गीतप्रणयो गीतसंसुरः ओम ऐं क्लीं भूर्भुवः स्वाहा चतुर्णी भर्गो देवीक्षितमे दियो यो नः प्रचोदयात् ओम ऐं क्लीं सकरणीं सौः सकरणीं त्रीं गीतप्रसन्नो गीतात्मा गीतलोलो गीतसुरः गीताश्रियो गीतमयो गीततत्त्वार्थकोविदः ओम ऐं क्लीं भूर्भुवः स्वाहा चतुर्णी भर्गो देवीक्षितमे दियो यो नः प्रचोदयात् ओम ऐं क्लीं सकरणीं सौः सकलाहरीं त्रीं गीतसंसेयन्ते गीतसङ्गीतशास्त्रः गीतार्थज्ञो गीतातत्त्वं गीताश्रियः ओम ऐं क्लीं भूर्भुवः स्वाहा चतुर्णी भर्गो देवीक्षितमे दियो यो नः प्रचोदयात् ओम ऐं क्लीं सकरणीं सौः सकलाहरीं त्रीं गीता सारोद गीत विकिरणास्रः गीतासिक्तो गीतलीनो गीता विहितसंसरः ओम ऐं क्लीं भूर्भुवः स्वाहा चतुर्णी भर्गो देवीक्षितमे दियो यो नः प्रचोदयात् ओम ऐं क्लीं सकरणीं सौः सकरणीं त्रीं गीते गीतभूते गीतप्रीतो गतालसः गीतवाच प्रभु गीतप्रभु गीततत्त्वार्थवित्तो ओम ऐं क्लीं भूर्भुवः स्वाहा चतुर्णी भर्गो देवीक्षितमे दियो यो नः प्रचोदयात् ओम ऐं क्लीं सकरणीं सौः सकलाहरीं त्रीं गीतो गीतविज्ञो गीता प्रवणचित्रः गतविगतविद्वेषो गीतसंसारमन्त्रः ओम ऐं क्लीं भूर्भुवः स्वाहा चतुर्णी भर्गो देवीक्षितमे दियो यो नः प्रचोदयात् ओम ऐं क्लीं सकरणीं सौः सकरणीं त्रीं गतमायो गतत्रासो गतदुःखोगतोत्सरः गतासु गतज्ञानो गतस्त्रासयो गतस्वाहा ओम ऐं क्लीं भूर्भुवः स्वाहा चतुर्णी भर्गो देवीक्षितमे दियो यो नः प्रचोदयात् ओम ऐं क्लीं सकरणीं सौः सकलाहरीं त्रीं गतार्थगतसङ्कल्पो गतविचारो गततर्को गताहितः ओम ऐं क्लीं भूर्भुवः स्वाहा चतुर्णी भर्गो देवीक्षितमे दियो यो नः प्रचोदयात् ओम ऐं क्लीं सकरणीं सौः सकरणीं त्रीं गतविघ्नो गतवायो गतनिवारकः गतवियदो गतवायो गतदोषो गतेः परः ओम ऐं क्लीं भूर्भुवः स्वाहा चतुर्णी भर्गो देवीक्षितमे दियो यो नः प्रचोदयात् ओम ऐं क्लीं सकरणीं सौः सकलाहरीं त्रीं गतसर्वविकारो गतकुञ्जितकुञ्जिरः गतकम्पितभूपृष्ठो गतरो गतकलमठः ओम ऐं क्लीं भूर्भुवः स्वाहा चतुर्णी भर्गो देवीक्षितमे दियो यो नः प्रचोदयात् ओम ऐं क्लीं सकरणीं सौः सकलाहरीं त्रीं गतसेन गतमानगतश्रमः
गतक्रोधो गतक्लानि गतम्लानो गतप्रमः ॐ ऐं ह्रीं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि नदियो यो नः प्रचोदयात् ॐ ऐं ऐं क्लीं अस्सकरणीं सौः सकला ह्रीं श्रीं गतभावगतभार्गवसंस्याः गयासुरधरश्चन्द्रः गयासुरवरप्रदः ॐ ऐं ह्रीं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं अस्सकरणीं सौः सकलां श्रीं गयावसो गयानाथो गयावपि नमस्कृतः गया तीर्थफलाध्यक्षो गया यत्र फलप्रदः ॐ ऐं ह्रीं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं अस्सकरणीं सौः सकलां श्रीं गयामयो गयाक्षत्रं गयाक्षत्रनिवासकृत गयावंसतो गायमधुवर्तनसत्करः ॐ ऐं ह्रीं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं अस्सकरणीं सौः सकला ह्रीं श्रीं गायको गायकवरो गायके स्थलप्रदः गायक प्रणयोगाता गायिका भयदायिकः ॐ ऐं ह्रीं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं अस्सकरणीं सौः सकलां श्रीं गायक प्रणस्पन्तो गायक प्रथमसुधा गायको गीतसमृद्धो गायकोत्कटविग्रहः ॐ ऐं ह्रीं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं अस्सकरणीं सौः सकलां श्रीं गार्गयो गायकेशो गायिकान्तरसिंहः गायिक प्रीतः सस्वत् गायिकादीनविग्रहः ॐ ऐं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं अस्सकरणीं सौः सकलां श्रीं गयोगे गणोगे चर्तोगे तत्त्ववित्तो गायिकत्रासग्रन्थो ग्रन्थतत्त्ववेचकः ॐ ऐं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं अस्सकरणीं सौः सकलां श्रीं गाढानुराग गाढाङ्गो गाढगंगा जलोन्वः गाढापगाढजलधि गाढप्रियो गतामयः ॐ ऐं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं अस्सकरणीं सौः सकलां श्रीं गाढप्रत्ययसंयोतो गाढानुग्रहप्रः गाढश्रेष्ठसाभिज्ञो गाढनिर्वृत्तसदकः ॐ ऐं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं अस्सकरणीं सौः सकलां श्रीं गंगाधरेष्टवृतो गंगाधर भयापः गंगाधर गुरु गंगाधर जातपद सदा ॐ ऐं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं अस्सकरणीं सौः सकलां श्रीं गंगाधर स्तुतो गंगाधर जगतस्मयः गंगाधर प्रियो गंगाधरो गंगाम्बु सुंदरः ॐ ऐं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं अस्सकरणीं सौः सकलां श्रीं गंगाजलरसस्वादचित्रो गंगातीर्यः गंगाजलप्रणयवान् गंगातीरविहारकुरुतो ॐ ऐं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं अस्सकरणीं सौः सकलां श्रीं गंगाप्रियो गंगाजलवाकानप्रसुधा गन्धमादर सभांसो गन्धमादर कुरुतो ॐ ऐं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं